गणपतये नमः ॐ श्रीगुरुभ्यो नमः ॐ श्रीनिलयाय विद्महे वेङ्कटेशाय धीमहे तन्नो हरि प्रचोदयात् श्रीवेङ्कटेश्वरद्वादशनामस्तोत्रम् अस्य श्रीवेङ्कटेशद्वादशनामस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप्छन्दः श्रीवेङ्कटेश्वरो देवता इष्टार्धे विनियोगः नारायणो जगन्नाथो वारिजासनवन्दितः स्वामी पुष्करनीवासी शङ्खचक्रगतातरः पीताम्बरदरो देवो गरुडासनशोभितः कमलायतलोचनः इन्दिरापतिगोविन्द चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः एतद्वादशनामानि त्रिसन्ध्यं यः पटेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसंवृत्तिमान् जनवश्यं राजवश्यं सर्वकामार्तसिद्धितं दिव्यतेजसमाप्नोधि दीर्घमायुश्च विन्तधी ग्रहरोगादिनाशं च कामिदार्तफलप्रदम् इह जन्मानि सौख्यं च विष्णुसायुज्यमाप्नुयात् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटेशद्वादशनामस्तोत्रम् हरि ओं तत्सत् અન્ય ચરણ નાસ્તી મામ ચરણ મમ ભાવેન રક્ષ રક્ષ રક્ષરક્ષજનાર્દના